श्रीगणेशाय नमः। उमामहेश्वरस्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरे पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां अतिसुन्दराभ्याम् अत्यन्तमासाक्तहृदम्बुजाभ्याम् अशेषलोकैकहिताङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वा नरलोचनाभ्यां राकासशाङ्का भमुकाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृताभ्यां। च विवर्जिताभ्याम् जनार्दनाब्जोद्भव पूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां वृषमेक्षणाभ्यां बिल्वच्छदामल्लिकदं वृदाभ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षण बद्धहृदाभ्यां समस्तदेवा सुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वा दशकं नरो यः ससर्वसौभाग्यफलानि भोक्ते शतायुरान्ते शिवलोकमेति। ॐ श्रीगणेशाय नमः। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता नानाजाते वधूनां हि बिम्बभूता महेश्वरे यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्म विष्णुस्तथा रुद्रा शक्राद्याः सर्वदेवता कटाक्षपाततो यस्या भवन्ति न भवन्ति च पिनानतस्तनी प्रौढा जघना च कृशोदरे चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभूनाना सर्वभूषणभूषितां दिव्यचर्मावृतं सस्वदथवापि दिगम्बरं भस्मोद्धूलित सर्वाङ्गं ब्रह्ममूर्घोघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मरे मुखं गोचीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभां सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितां पूर्णेन्दुवेदेनाम्भोजं सूर्यसोमाग्निवर्चसां सर्वाङ्गं सुन्दरं कम्बु ग्रीवं चाति मनोहराम् आजानुबाहुपुरुषं नागयज्ञोपवेतनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामरूपं महादेवं गुरूणां प्रथमं गुरुं स्वयज्योतिस्वरूपं। तमानन्दात्ममानमद्वयम्। यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जाता समस्तदेवानां मन्ये सा च नियामकः। नीलकण्ठमुमं देवं विश्वेशं पापनाशनं हृदे पद्मे तथा सूर्ये वह्नौ च चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्धोगमाश्रितः। एवं चिन्तयतस्तस्य योगिनो मानसं स्थिताम्। यदा जातं तदा सर्व प्रपञ्चरहितं शिवम् प्रपञ्चकरणं देवं वाङ्मनःसगोचरम् प्रयाति स्वात्मना योगे पुरुषं दिव्यमद्भुतम्। तमसः स्वात्ममोहस्य परं तेन विवर्जितम्। साक्षिणं सर्वबुद्धीनां बुद्ध्यादि परिवर्जितम्। उमासहायो भगवान् सगुणः परिकीर्तितः। निर्गुणश्च स एवायं यतो ह्यन्योऽस्ति कश्चन। ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम्। अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम्। एकादशेन्द्रियाण्यन्तः कारणं च चतुर्विधम्। प्राणा पञ्चमहाभूता पञ्चकेन समन्विताः। दिशश्च प्रदिशस्तद्वदुपरिष्टादधोऽपि च। स्वेदजादीनि भूतानि ब्रह्माण्डं च विराङ्वपुः। विराण् हिरण्यगर्भश्च जीव ईश्वर एव च। माया तत्कार्यमखिलं वर्तते सदसच्च यत्। यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। रुद्राष्टकम्। नमामि समीशान निर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम्। निराकारमोङ्कार मूलं तुरीयं गिरा ज्ञानगोतीतमीशं गिरीशं करालं महाकाल कालं कृपालं गुणागार संसार पारं नतोऽहम्। तुषाराधिसङ्काश गौरं गभीरं मनोभूतकोटि प्रभाश्री शरीरं स्फुरल्लोलिकल्लोलिनी चारुगङ्गा लसद्भाल बालेन्दु कण्ठे भुजङ्गा चलत् कुण्डलं भ्रू सुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्मां वरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकृष्टं प्रगल्भं परेशं मखण्डम् अजं भानुकोटि प्रकाशं त्रयः शूल निर्मूल। नमशूलपाणिं भजेऽहं भवानी प्रतिभावगम्यं कलातीतकल्याण कल्पान्तकारी सदा सच्चिदानन्द दाता पुरारे चिदानन्द सन्दोह मोहापहारे प्रसीद प्रसीद प्रभो मन्मथारे नयावन् उमानाथ पादारविन्दं भजमति हलोके परे वा नराणां न तावत् सुखं शान्ति सन्तापनाशं प्रसीद प्रभो सर्वभूताधिवासं न जानामि योगं जपं नैव पूजां न तोऽहं सदा सर्वदासम्भुतोभ्यं जराजन्मदुःखौ गताताप्यमानं प्रभो पाहि आपन् नमामि शम्भो नमामि शम्भो नमामि शम्भो प्रभो पाहि आपन् नमामि शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतोषये ये पठन्ति नरा भक्त्या तेषां शम्भो प्रसीदति। ॐ श्री गणेशाय नमः। उमामहेश्वर स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदेश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां। पञ्चाक्षरे पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासाक्तहृदम्बुजाभ्याम् अशेषलोकैकहिताङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वा नरलोचनाभ्यां राकासशाङ्का भमुकाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृताभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषमेक्षणाभ्यां बिल्वच्छदामल्लिकदं वृदाभ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृदाभ्यां समस्तदेवा सुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वा दशकं नरो यः ससर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। ॐ श्री गणेशाय नमः। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता। नानाजाते वधूनां हि बिम्बभूता महेश्वरे यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति। इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा। ब्रह्म विष्णुस्तथा रुद्रा शक्राद्याः सर्वदेवता। कटाक्षपाततो यस्या भवन्ति न भवन्ति च। पिनानतस्तनी प्रौढा जघना च कृशोदरे। चन्द्राननामीननेत्रा केशभ्रमरमण्डिता। सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी। काञ्ची गुणेन चित्रेण वलयाङ्गदनूपुरेः। हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि। मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः। विराजिता ह्यनोपम्या रूपाभूषणभूषणा। जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी। तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं। ब्रह्मादीनां प्रभूनाना सर्वभूषणभूषितां। दिपिचर्मावृतं शश्वदथवापि दिगम्बरं। भस्मोद्धूलित सर्वाङ्गं ब्रह्ममूर्घोघमालिनं। तथैव चन्द्रखण्डेन विराजितजटातटं। गङ्गाधरं स्मरे मुखं गोचीरधवलोज्ज्वलं। कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं। सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितं। पूर्णेन्दुवेदेनाम्भोजं सूर्यसोमाग्निवर्चसां। सर्वाङ्गं सुन्दरं कम्बु ग्रीवं चाति मनोहरम्। आजानुबाहुपुरुषं नागयज्ञोपवेतनं। पद्मासनसमासीनं नासाग्रन्यस्तलोचनं। वामरूपं महादेवं गुरूणां प्रथमं गुरुं। स्वयज्योतिस्वरूपं तमानन्दात्ममानमद्वयं। यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान्। जाता समस्तदेवानां मन्ये सा च नियामकः। नीलकण्ठमुमं देवं विश्वेशं पापनाशनं। हृदये पद्मे तथा सूर्ये वह्नौ च चन्द्रमण्डले। कैलासादिगिरौ वापि चिन्तयेद्धोगमाश्रितः। एवं चिन्तयतस्तस्य योगिनो मानसंस्थितां। यदा जातं तदा सर्व प्रपञ्चरहितं शिवं। प्रपञ्चकरणं देवं वाङ्मनस्सगोचरं। प्रयाति स्वात्मना योगे पुरुषं दिव्यमद्भुतं। तमसः स्वात्ममोहस्य परं तेन विवर्जितं। साक्षिणं सर्वबुद्धीनां बुद्ध्यादि परिवर्जितम्। उमासहायो भगवान् सगुणः परिकीर्तितः। निर्गुणश्च स एवायं यतो यन्योऽस्ति काश्चन। ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम्। अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम्। एकादशेन्द्रियाण्यन्तः कारणं च चतुर्विधम्। प्राणा पञ्चमहाभूता पञ्चकेन समन्विताः। दिशश्च प्रदिशस्तद्वदुपरिष्टदधोऽपि च। स्वेदजादीनि भूतानि ब्रह्माण्डं च विराङ्वपुः। विराण्डहिरण्यगर्भश्च जीव ईश्वर एव च। माया तत्कार्यमखिलं वर्तते सदसच्च यत्। यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। रुद्राष्टकम् नमामि समीशान निर्वाणरूपं। विभुं व्यापकं ब्रह्मवेदस्वरूपं। निजं निर्गुणं निर्विकारं। निर्विकल्पं निरेहं चिदाकाशमाकाशवासं भजेऽहं निराकारमोङ्कार मूलं तुरीयं गिराज्ञानगोति तमीशं गिरीशं करालं महाकाल कालं कृपालं गुणागार संसार पारं नतोऽहं तुषाराधिसङ्कास गौरं गभीरं मनोभूतकोटि प्रभाश्रे शरीरं स्फुरल्लोलिकल्लोलिनी चारुगङ्गा लसद्भाल बालेन्दु कण्ठे भुजङ्गा चलत्कुण्डलं भ्रू सुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्मां वरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकृष्टं प्रगल्भं परेशं मखण्डं अजं भानुकोटे प्रकाशं त्रयः शूल निर्मूल नमशूलपाणिं भजेऽहं भवानी प्रतिभावगम्यं कलातीतकल्याण कल्पान्तकारी सदा सच्चिदानन्द दाता पुरारे चिदानन्द सन्दोह मोहापहारे प्रसीद प्रसीद प्रभो मन्मथारे नयावद् उमानाथ पादारविन्दं भजमति हलोके परे वा नराणां न तावत् सुखं शान्ति सन्तापनाशं प्रसीद प्रभो सर्वभूताधिवासं न जानामि योगं जपं नैव पूजां नतोऽहं सदा सर्वदा शम्भुतोभ्यं जरा जन्म दुःखौ गताताप्यमानं प्रभो पाहि आपन् नमामि शम्भो नमामि शम्भो नमामि शम्भो प्रभो पाहि आपन् नमामि शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतोषये ये पठन्ति नरा भक्त्या तेषां शम्भो प्रसीदति। ॐ। श्रीगणेशाय नमः। उमामहेश्वरस्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरे पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां अतिसुन्दराभ्याम् अत्यन्तमासाक्तहृदम्बुजाभ्याम् अशेषलोकैकहिताङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वा नरलोचनाभ्यां राकासशाङ्का भमुकाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृताभ्यां। च विवर्जिताभ्याम् जनार्दनाब्जोद्भव पूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां वृषमेक्षणाभ्यां बिल्वच्छदामल्लिकदं वृदाभ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षण बद्धहृदाभ्यां समस्तदेवा सुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वा दशकं नरो यः ससर्वसौभाग्यफलानि भोक्ते शतायुरान्ते शिवलोकमेति। रुद्राष्टकम् नमामि समीशान निर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरेहं चिदाकाशमाकाशवासं भजेऽहं निराकारमोङ्कार मूलं तुरीयं गिराज्ञानगोति तमीशं गिरीशं करालं महाकाल कालं कृपालं गुणागार संसार पारं नतोऽहं तुषाराधिसङ्कास गौरं गभीरं मनोभूतकोटि प्रभाश्रे शरीरं स्मुरल्लोलिकल्लोलिनी चारुगङ्गा लसद्भाल बालेन्दु कण्ठे भुजङ्गा चलत कुण्डलं भ्रू सुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्मां वरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकृष्टं प्रगल्भं परेशं मखण्डं अजं भानुकोटे प्रकाशं त्रयः शूल निर्मूल नमशूलपाणिं भजेऽहं भवानी प्रतिभावगम्यं कलातीतकल्याण। कल्पान्तकारी सदा सच्चिदानन्द दाता पुरारे। चिदानन्द सन्दोह मोहापहारे प्रसीद प्रसीद प्रभो मन्मथारे। न यावद् उमानाथ पादारविन्दं भजन्ति लोके परे वा नराणां न तावत् सुखं सन्ति सन्तापनाशं। प्रसीद प्रभो सर्वभूताधिवासं। न जानामि योगं जपं नैव पूजां न तोऽहं सदा सर्वदासम्भुतोभ्यं। जरा जन्म दुःखौ गताताप्यमानं प्रभो पाहि आपन् नमामि शम्भो नमामि शम्भो नमामि शम्भो प्रभो पाहि आपन् नमामि शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतोषये ये पठन्ति नरा भक्त्या तेषां शम्भो प्रसीदति।